हरिओम सर्वेभ्यो नमो नमः। वाचन श्रृंखला में आज आप मेघदूत का श्रवण करेंगे, जो कि मंदाक्रांता छंद में है। कश्चित् कांता विरह गुरुणा स्वाधिकारात् प्रमत्तः सापेनास्तङ्गमित महिमा वर्षभोगेण भर्तुः यक्षश्चक्रे जनकतनया स्नानपुण्योदकेषु स्निग्धच्छाया तरुषु वसतिं रामगिर्याश्रमेषु तस्मिन्नद्रौ कतिचिद्बलाद् विप्रयुक्तः सकामी नीत्वामाशान् कनकवलय भ्रंशरिक्तप्रकोष्ठः आषाढस्य प्रथमदिवसे मेघमाश्लिष्टशानुं वप्रक्रीडा परिणतगज प्रेक्षणीयं ददर्श तस्य स्थित्वा कथमपि पुरः कौतुकाधान हेतु अन्तर्वाष्पश्चिरमनुचरो राजराजस्य दध्यौ मेघालोके भवति सुखिनो अप्यन्यथा वृत्ति चेतः कण्ठाश्लेषप्रणयिनि जने किं पुनर्दूरसंस्थे प्रत्यासन्नेन भसिदयिता जीवितालम्बनार्थी जीमूतेन स्वकुशलमयीं हारयेष्यन् प्रवृत्तिं सप्रत्यग्रैः कुटुजकुशमैः कल्पितार्घाय तस्मै प्रीतः प्रीति प्रमुखवचनं स्वागतं व्याजहार धूमज्योतिः सलिलमरुतां सन्निपातः क्व मेघः सन्देशार्थाः क्व पटुकर्णैः प्राणिभिः प्रापणीयाः इत्यौत्सुक्यादपरिगणयन् गुह्यकस्तं ययाचे कामार्ता हि प्रकृते कृपणाश्चेतनाचेतनेषु जातं वंशे भुवन विदिते पुष्करावर्तकानां जानामि त्वां प्रकृते पुरुषं कामरूपं मघोनः तेनार्थे त्वं त्वयि विधिवशात् दूरबन्धुर्गतोऽहं याच्यामोघावरमधिगुणे नाधमे लब्धकामान् सन्तप्तानां त्वमसि शरणं तत्पयोदप्रियाया सन्देशं मे हर धनपति क्रोधविश्लेषितस्य गन्तव्याते वसतिरलका नाम यक्षेश्वराणां वायुद्यानस्थितहरशिरश्चन्द्रिकाधौतहर्म्यां त्वामारूढं पवनपदवीम् उद्गृहीतालकान्ता
प्रेक्षिष्यन्ते पथिकवनिता प्रत्ययादाश्वसत्यः कः सन्नद्धे विरह विधुरां त्वय्युपेक्षेत जायां न स्यादन्योऽप्यहमिव जनो यः पराधीन वृत्तिः तां चावश्यं दिवसगणना तत्परामेकपत्नीम् अव्यापन्नां विहत गति अव्यापन्नां विहत गतिर्द्रक्ष्यसि भ्रातृजायाम् आशाबन्धः कुसुमसदृशं प्रायशो ह्यङ्गनानां सद्यः पाति प्रणयहृदयं विप्रयोगे रुणद्धिः मन्दं मन्दं नुदति पवनश्चानुकूलो यथा त्वां वामश्चायं नदति मधुरं चातकास्ते सगन्धः गर्भाधानक्षणपरिचयान् नूनमाबद्धमालाः सेविष्यन्ते नयनसुभगं खेभमन्तं बलाकाः कर्तुं यच्च प्रभवति महिम् उच्छिलिन्द्रां वन्ध्यां तच्छ्रुत्वा ते श्रवणशुभगं गर्जितं मानसोत्काः आकैलासाद्विषकिसलयखेदपाथेयवन्तः सम्पत्स्यन्ते नभसि भवतो राजहंसासहायाः आपृच्छस्व प्रियसखममुं तुङ्गमालिङ्गशैलम् वन्दैः पुंसां रघुपतिपदैः अङ्कितं मेखलासु काले काले भवति भवतो यस्य संयोगमेत्य स्नेहव्यक्तिश्चिरविरहजं मुञ्चतो वाष्पमोष्णं मार्गं तावत् शृणु कथय मार्गं तावत् शृणु मार्गं तावत् शृणु कथयत् स्वत्प्रयाणानुरूपं मार्गं तावत् शृणु कथयतः त्वत्प्रयाणानुरूपं मार्गं तावत् शृणु कथयतः त्वत्प्रयाणानुरूपं सन्देशं मे तदनु जलद श्रोष्यसि श्रोत्रपेयं खिन्नः खिन्नः शिखरिसुपदं न्यस्य गन्तासि यत्र क्षीणः क्षीणः परिलघुपयः स्रोतसां चोपभुज्य अद्रेह शृङ्गं हरति पवनः किंस्विदेत्युन्मुखीभिः दृष्टोत्साहश्चकितं मुग्धसिद्धाङ्गनाभिः स्थानादस्मात् सरसनिचुलात् उत्पतोदङ्मुखः खं दिङ्नागानां
पथि परिहरन् स्थूलहस्तावलेपान् रत्नच्छाया व्यतिकर इव प्रेक्ष्यमेतत्पुरस्तात् वल्मीकाग्रात् प्रभवति धनु खण्डमाखण्डलस्य येन श्यामं वपुरतितरां कान्तिमापत्स्यतीति वर्हिणेव स्फुरति रुचिना गोपवेशस्य विष्णोः त्वय्यायत्तं कृषिफलमिति भ्रूविलासानभिज्ञैः प्रीतिस्निग्धैः जनपदवधू लोचनैः पीयमानः सद्यशिरोत्कर्षणशूरभिः क्षेत्रमारुह्यमालं किञ्चित् पश्चाद्व्रजलघुगतिः भूय एवोत्तरेण त्वामासार प्रशमितवनो पल्लवं साधुमूर्ध्ना वक्षत्यध्वश्रमपरिगतं सानुमानाम्रकूटः न क्षुद्रोऽपि प्रथम अपेक्षया संश्रयाय प्राप्तिमित्रे भवति विमुखः किं पुनः यस्तथोच्चैः छन्नोपान्तः परिणतफलद्योतिभिः काननाम्रैः त्वय्यारूढे शिखरमचलः स्निग्धवेणीसवर्णे नूनं यास्यत्यमरमिथुन प्रेक्षणीयामवस्थां मध्ये श्यामः स्तन इव भुवः शेषविस्तारपाण्डुः स्थित्वा तस्मिन् वनचरवधू भोक्तकुञ्जे मुहूर्तं तोयोत्सर्गद्रुततरगतिस्तत्परं वर्त्मतीर्णः रेवां द्रक्षशुपलविषमे विन्ध्यपादे विशीर्णां भक्तिक्षेदैः इव विरचितां भूतिमङ्गे गजस्य तस्यास्तेक्तैः वनगजमदैः वासितं वान्तवृष्टिः जम्बूकुञ्जप्रतिहतरयं तोयमादाय गच्छेः अन्तःसारं घनतुलयितुं नानिलः सख्यति त्वाम् रिक्तः सर्वो भवति हि लघुः पूर्णता गौरवाय नीपं दृष्ट्वा हरितकपिशं केसरैर्धरूढैः आविर्भूतप्रथममुकुलाः कन्दलीश्चानुकक्षं जग्ध्वारण्डेष्वधिकसुरभिं गन्धमाघ्राय चोर्व्याः सारङ्गास्ते जललवमुचः सूचयिष्यन्ति मार्गम् अम्भोबिन्दुग्रहणचतुरांश्चातकान् वीक्ष्यमाणाः श्रेणीभूताः परिगणनया
निर्दिशन्तो बलाका त्वामाशाद्यस्तनितसमये मानयिष्यन्ति सिद्धाः सोत्कम्पानि प्रियसहचरी सभ्रमालिङ्गितानि उत्पश्यामि द्रुतमपि सखे मत्प्रियार्थं यासो कालक्षेपं ककुभसुरभौ पर्वते पर्वतेति शुक्लापाङ्गैः सजलनयनैः स्वागते कृत्यकेकाः प्रत्युद्यातः कथमपि भवान् गन्तुमाशोऽव्यवस्येत् पाण्डुच्छायोपवनवृतयः केतकैः सूचिभिन्नैः नीडारम्भैः गृहबलिभुजाम् आकुलग्रामचैत्याः त्वय्यासन्ने परिणतफल श्यामजम्बूवनान्ताः सम्पत्स्यन्ते कतिपयदिनस्थायि हंसादशार्णाः तेषां दीक्षो प्रथितविदिशा लक्षणां राजधानीं गत्वा सद्यः फलमविकलं कामुकत्वस्य लब्धा तिरोपान्तस्तनितशुभगं पास्यसि स्वादु यस्मात् शभ्रुभङ्गं मुखमिव पयो वेत्रवत्याश्चलोर्मि नीचैराख्यं गिरिमधिवसेस्तत्र विश्रामहेतो त्वत्सम्पर्कात् पुल्कितमिव प्रौढकूष्मैकदम्बैः यः पुण्यस्त्रीरतिपरिमलोद्गारिभिः नागराणाम् उद्दामाने प्रथयति शिला विस्मभिः यौवनानि विश्रान्तः सव्रजवन विश्रान्तः सनव्रजवन नदीतीरजातानि सिञ्चन् नुद्यानानां नवजलकणैः यूथिकाजालकानि गण्डस्वेदापनयनरुजा क्लान्तकर्णोत्पलानां छायादानात् क्षणपरिचितः पुष्पलाविमुखानां वक्रपन्था यदपि भवतः प्रस्थितस्योत्तराशां शौधोत्सङ्गप्रणयविमुखो मास्मभूरुज्जयिन्या विद्युद्दामस्फुरितचकितैस्तत्र पौराङ्गनानां लोलापाङ्गैः यदि न रमसे लोचनैः वञ्चितोषि विकिक्षोभस्तनितविहग श्रेणिकाञ्चीगुणाया संसर्पन्त्यास्खलितशुभगं दर्शितावर्तनाभिः निर्विन्ध्यायाः पथि भवरसाभ्यन्तरः सन्निपत्य स्त्रीणाम् आद्यं प्रणयवचनं
विभ्रमो हि प्रियेषु बीडीभूतप्रतनु सलिला असावती यस्य सिन्धुः पाण्डुच्छाया तटरुहतरु भ्रंशिभिर्जीर्णपर्णैः सौभाग्यं ते सुभगविरहा वस्थया वै जयन्ति कार्षम्येन त्यजति विधिना सतवैयेवोपपाद्यः प्राप्यावन्ति नुदयन कथा कोविदग्रामवृद्धान् पूर्वोदेष्टामनुसरपुरीं श्रीविशालां विशालां स्वल्पीभूते सुचरितफले स्वर्गिणां गां गतानां शेषैः पुण्यैः हृतमिव दिवः कान्तिमत्खण्डमेकं दीर्घीकुर्वन् पटुमदकलं कूजितं सारसानां प्रत्युषेषु स्फुटितकमला मोदमैत्रीकषायः यत्र स्त्रीणां हरति सुरत ग्लानिमङ्गानुकूलः क्षिप्रावातः प्रियतम इव प्रार्थनाचाटुकारः हारांस्तारांस्तरलगुटिकान् कोटिशः शङ्खसूक्तिः सस्पश्यामान्मरकतमणिन्मयूखप्ररोहान् दृष्ट्वा यस्यां विपणिरचितान् विद्रुमाणां च भङ्गान् संलक्ष्यन्ते सलिलनिधयस्तोयमात्रावशेषाः प्रद्योतस्य प्रियदुहितरं वत्सराजोऽत्र जहरे हैमन्तालद्रुमवनमभूत् अत्र तस्यैव राज्ञः अत्रोद्भ्रान्तः किल नलगिरिः स्तम्भमुत्पाट्य दर्पात् इत्यागन्तुं रमयति जनो यत्र बन्धुनभिज्ञः पत्रस्यामादिनकरः यस्पर्धिनो यत्र वाहा शैलोद्ग्रासस्त्वमिव करिणो वृष्टिमन्तः प्रभेदात् योधाग्रण्यः प्रतिदशमुखं संयुगेतस्थिमांसः प्रत्यादेष्टाभरणरुचयश्चन्द्रहासव्रणाङ्कैः जालोद्गीर्णैः उपचितवपुः केशसंस्कारधूपैः बन्धुप्रीत्या भवनशिखिभिः दत्तनृत्योपहारः हर्मेश्वस्याः कुसुमसुरभिषु अध्वखेदं नयेथाः लक्ष्मीं पश्यन् ललितवनिता पादरागाङ्कितेषु भर्तुकण्ठक्षवीरितिगणैः सादरं वीक्ष्यमाणः पुण्यं यायास्त्रिभुवन गुरोर्धामचण्डीश्वरस्य धूत्योदानं
द्यूतोद्यानं कुवलयरजो गन्धेभिः गन्धवत्यास्तोयक्रीडा निरतयुवती स्नानतीर्थैः मरुद्भिः। अप्यस्मिन् अप्यन्यस्मिन्, अप्यन्य अपि शब्द है और अन्य शब्द है। अप्यन्यस्मिन् जलधर महाकालमासाद्य काले, अप्यन्यस्मिन् जलधर महाकालमा, अप्यन्यस्मिन् जलधर महाकालमासाद्य काले स्थातव्यं